హరి ఓం శ్రీమన్నారాయణీము తొంభై ఏడవ దశకము ఉత్తమ భక్తి ప్రార్థనా మార్కండేయోపాఖ్యానము త్రైగుణ్యాన भवति हि ही भुवने हीनमध्योत्तमं यत् हीनमध्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं वसतिरपि सुखं कर्म चाहारभेदाः कर्म चाहारभेदाः त्वक्षेत्र त्वन्निषेवादितु त्वक्षेत्र यदिह पुनस्तत्परं तत्तु सर्वं यदिह पुनस्तत् परं तत्तु सर्वम् तदनु भजनतो तदनुभजनतो तदनुभजनतो मङ्क्षुसिद्धो भवेयम् मङ्क्षुसिद्धो भवेयम् त्रैगुण्याद्भिन्नरूपम् भवति हि भुवने हीनमध्योत्तमम् यत् श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः त्वक्षेत्रत्वन्निषेवारितु यदिह पुनस्त्वत्परम् तत्तु सर्वम् प्राहुर्नैर्पुण्यनिष्टम् तदनुभजनतो मङ्क्षुसिद्धो भवेयम् त्वयिन्यस्तचित्तः त्वयि एव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्तैः सेव्यमानानपि भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् चरितचरानाश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादिष्वपि च दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमान सममतिर्मुच्यमान स्पर्धासूयादिदोषः स्पर्धासूयादिदोषः सततमखिलभूतेषु सततमखिलभूतेषु सम्पूजये त्वां सम्पूजये त्वां त्वय्येवन्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्धम् भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् दस्यौमिप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमान स्पर्धासुयादि दोषः सततमखिलभूतेषु सम्पूजये त्वाम् त्वद्भावो भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिं स्फुरति न विदशं तावदेवं ह्युपास्तिं कुर्वन्नैकात्म्यबोधे कुर्वन्नैकात्म्यबोधे झटिति विकसति झटिति विकसति त्वन्मयोऽहं चरेयम् त्वन्मयोऽहं चरेयम् त्वद्धर्मस्यास्य तावत् त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव तस्मात् सर्वात्मनैव प्रदिश मम विभो प्रदिश मम विभो भक्तिमार्गम् मनोज्ञम् भक्तिमार्गम् मनोज्ञम् त्वद्भावो य स्फुरति न विशदम् तावदेवं युवास्तिम् कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोहं चरेयम् त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गम् मनोज्ञम् तं चैनम् भक्तियोगम् तं चैनम् ोगम् द्रढयितु मयि मे साध्यमारोग्यमायुः द्रढयितु मयि मे साध्यमारोग्यमायुः दिष्ट्या तत्रापि सेव्यं दिष्ट्या तत्रापि सेव्यं तव चरणमहो महो भेषजायेव दुग्धम् तव चरणमहो महो भेषजायेव दुग्धम् मार्कण्डेयो हि पूर्वम् मार्कण्डेयो हि पूर्वम् गणकनिगदित द्वादशाब्दायुरुच्चैः गणकनिगदित द्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां सेवित्वा वत्सरं त्वां तव भटनिव हैर्द्रवय तव भटनिव हैर्द्रवय मासमृत्युम् भक्तियोगं द्रढयितु द्रढयितुमयि मे साध्यमारोग्यमायुः दृष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजायेव दुग्धम् मार्कण्डेयो हि गणकनिगदित द्वादशब्दायुरुच्चैः सेवित्वा सरं त्वां तव भटनिवहै मार्कण्डे यश्चिरायुः मार्कण्डेयश्चिरायुः मार्कण्डेयश्चिरायुः स खलु पुनरपि त्वत्परः सखलु पुनरपि परः पुष्पभद्रातीरे पुष्पभद्रातीरे निन्ये तपस्य न तुल निन्ये तपस्यन्नतुल सुखरतिः षट् तु मन्वन्तराणि षट् मन्वन्तराणि देवेन्द्र सप्तमस्तं देवेन्द्रस् सप् मस्तम् सुरयुवति मरुन् मन्मथैर्मोहयिष्यन् सुरयुवति मरुन् मन्मथैर्मोहयिष्यन् योगोष्म पप्लुष्यमाणैर्नतु योगोष्मप्लुष्यमाणैर्नतु पुनरसकत्वज्जनं निर्जयेत् कः पुनरसकत्वर्जनं निर्जयेत्स्कः मार्कण्डेयस्य रायुः स खलु पुनरपि त्परः पुष्पभद्रातीरे निन्ये तपस्यलसुखरतिः षट् तु मन्वन्तराणि देवेन्द्र सप्तमस्तम् सुरयुवतिमरुन्मन्मथैर्योहयिष्यन् योगोष्मप्लुष्यमाणैर्न तु पुनरसकत्वज्जनं निर्जयेत् प्रीत्या नारायणाख्यः प्रीत्या नारायणाख्यः त्वमथ नरसखः मदनरसकः प्राप्तवानस्य पार्श्वम् प्राप्तवानस्य पार्श्वम् दुष्ट्यातोयमानः दुष्ट्यातोूयमानः स तु विविधवरैर्लोभितो नानुमेने स तु विविधवरैर्लोभितो नानुमेने द्रष्टुं मायां त्वदीयाम् द्रष्टुं मायां त्वदीयाम् किल पुनर्वृणोद्भक्ति तृप्तान्तरात्मा किल पुनरवृणो भक्ति माया दुःखा न भिज्ञस् तदपि माया दुःखा न विज्ञस्तदपि मृगयते नूनमाश्चर्य हेतोः मृगयते नूनमाश्चर्यहेतोः प्रीत्या नारायणाख्यः त्वमधनरसखः प्राप्तवानस्य पार्श्वम् तुष्ट्या तुष्टूयमानः स तु विविधवरैर्लोभितो नानुमेने द्रष्टुं मायाम् त्वदीयां किल पुनरवृणोद्भक्ति माया दुःखानभिज्ञस्तदपि मृगयते नो न या ते त्वय्या सुवाता कुल या ते त्वय्या सुवाता जलदगलत् तोय पूर्णातिघूर्णत् सप्तार्णोरासिमग्ने तो पूर्णातिघूर्णत् सप्तार्नोरासिमग्ने जगति सतु सप्तार्नो रासिमग्ने जगति सतु जले सम्भ्रमन् वर्षकोटिः जले सम्भ्रमन् वर्षकोटिः दीनः प्रैक्षिष्ट दूरे दीनह प्रैश्चिष्ट दूरे वटदलशयनम् कञ्चिदाश्चर्यबालम् वटदलशयनम् कञ्चिदाश्चर्यबालम् त्वामेवस्यामलाङ्गम् त्वामेवस्यामलाङ्गम् वदन सरसिजन्यस्तपादाङ्गुलिकम् वदन सरजिनन्यस्तपादाङ्गुलिकम् या ते त्वय्या सुवाताकुल जलदगलतोपूर्णातिघूर्णत् सप्तार्णोराशिमग्ने जगति स तु जले सम्भ्रमन् वर्षकोटिः दीनः प्रैक्षिष्टदूरे दूरे वटदल कञ्चिदाश्चर्यबालम् मेवस्यामलाङ्गम् वदनसरसि जन्यस्तपादा मुळीकम् दृष्ट्वा त्वां हृष्टरोमा दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतः स्प्रष्टु कामो मुनीन्द्रः त्वरितमुपगतः स्प्रष्टु कामो मुनीन्द्रः श्वासेनान्तर्निविष्टः श्वासेनान्तर्निविष्टः पुनरिह सकलम् पुनरिह सकलं दृष्टवान् विष्टपौघं दृष्टवान् विष्टपौघं भूयोऽपि श्वासवातैः भूयोऽपि श्वासवातैः बहिरनुपतितो वीक्षितैः बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोदा कामस्त्वयि मोदा कामस्त्वयि पिहिततनौ विहित् तनौ स्वाश्रमे प्राग्वदासीत् स्वाश्रमे प्राग्वदासीत् दृष्ट्वा हृष्टरोमा त्वरितमुपगतः स्प्रष्टु कामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलम् विष्टपौघम् भूयोऽपि श्वासवातैः बहिरनुपतितो वीक्षितस्तत्कटाक्षैः मोदाु कामस्त्वयि पिहिततनौ स्वाश्रमे प्राग्वदासीत् गौर्या सार्धं तदग्रे गौर्या सार्धं तदग्रे पुरभिदथा उरभिदध गतस्त्वत्प्रिय प्रेक्षणार्थी गतस्त्वत्प्रिय प्रेक्षणार्थी सिद्धा नेवास्य दत्त्वा सिद्धा स्वयमयम स्वयमयमा जरामृत्युतादीन् गतोऽभूत् जरामृत्युतादीन् गतोऽभूत् एवं त्वत्सेवयैवम् ेवयैव स्मररि पुरपि स स्मर पुरपि स प्रीयते येन तस्मात् प्रीयते येन तस्मात् मूर्तित्रय्यात्मकस्त्वम् मूर्तित्रय्यात्मकस्त्वं ननु सकल नियन्तेति स ननु सकलनीयन्तेति सुव्यक् व्यक्तमासीत् गौर्या सार्धं तदग्रे पुरभिदधस्त्वत्प्रिय प्रेषणार्थी सिद्धा निवास्य दत्त्वा स्वयमयम जरामृत्युतादीन् गतोऽभूत् एवं त्वत्सेवयैव स्मर पुरपि स प्रीयते येन तस्मात् मूर्ति ननु सकलनीयन्तेति सुव्यक्तमासीत् त्रयंशेस्मिन् सत्यलोके त्रयंशेस्मिन् सत्यलोके विधि हरिपुरभिन् मन्दिराण्यूर्ध्वमूर्ध्वम् विधिहरिपुरभिन्वन् मन्दिराण्यूर्ध्वमूर्ध्वम् तेभ्योऽप्यूर्ध्वं तु तेभ्यो पूर्व्यं तु माया विकृतिविरहितो माया विकृतिविरहितो भाति वैकुण्ठलोकः भाति वैकुण्ठलोकः तत्र त्वं कारणाम्भस्यपि तत्र कारणाम्भस्यपि पशुपकुले शुद्ध सत्त्वयि करूपी पशुपकुले शुद्ध सत्त्वयि करूपी सच्चिद् ब्रह्मा द्वयात्मा सच्चिद्ब्रह्मा द्वयात्मा पवनपुरपते पवनपुरपते पाहि माम् सर्वरोगात् पाहि मा सर्वरोगात् सेस्मिन् सत्यलोके विधिहरिपुरभिन् मन्दिराण्यूर्ध्वमूर्ध्वम् तेभ्योऽप्यूर्ध्वम् तु मा, माया विकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वम् कारणाभस्यपि ಪಶುಪಕುಲೆ ಪವನ ಪುರಪತ್ತ ಉತ್ತಮ ಭಕ್ತಿ ಪ್ರಾರ್ಥನಾ ಮಾರ್ಕಂಡೇಯೋಪಾಖ್ಯಾನ ಅನು ತೊಂಬೋ ದಶಮ ಸಪ್ತಮ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓಂ